अत्र अत्र बालकः क्रीडति। तत्र तत्र वृक्षः वर्धते। यत्र तत्र यत्र जलम् अस्ति तत्र जीवनम् अस्ति। कुत्र तत्र कुत्र भवतः गृहम् अस्ति तत्र एव मम मित्रं वसति। अग्रे अग्रे शिक्षकः तिष्ठति। पश्चात् पश्चात् छात्राः उपविशन्ति। एकत्र वयम् एकत्र भोजनं कुर्मः। पृथक् ते पृथक् कार्यं कुर्वन्ति। सर्वत्र सुगन्धः सर्वत्र व्याप्तः। कुत्रचित् कुत्रचित् जलम् अस्ति। कुतश्चित् न कुतश्चित् ध्वनिः श्रूयते। इतस्ततः पक्षिणः इतस्ततः उड्डयन्ति।